रतो वान्ति देवाय तदानश्चकराजरसान्तनूनां रासो यतदा पितरो भवन्ति मानो मधियाधिरेखता जुर्गान्तो अदितद्यौरादितिरान्तारिक्षमादितिर्माता स पिता स पुत्रः विषमेदेवा पञ्चजना अदितिर्जातमदितिर्जनिर्वाम्बाद्यौः शान्तिरान्तारिक्षक्कु शान्तिः पृथिवी शान्तिरापः शान्तिरोखरयः शान्तिः वनस्पतयः शान्तिर्विश्वेदेवाः शान्तिर्ब्रह्म शान्तिः सर्वगु शान्तिः शान्तिरेव शान्तिः सामा शान्तिरेधि जतो जतः समीहसे ततो नो अभयं कुरु सन्नः कुरु प्रजाभ्यो भयन्नः पशुभ्यः। श्रीमन्महागणाधिपतये नमः। लक्ष्मीनारायणाभ्यां नमः। उमामहेश्वराभ्यां नमः। वाणीहिरण्यगर्भाभ्यां नमः। सचीपुरन्दराभ्यां नमः। मातापितृचरणकमलेभ्यो नमः। गुरुचरणकमलेभ्यो नमः। तदेवताभ्यो नमः। कुलदेवताभ्यो नमः। ग्रामदेवताभ्यो नमः। स्थानदेवताभ्यो नमः। वास्तुदेवताभ्यो नमः। सर्वेभ्यो देवेभ्यो नमः। सर्वेभ्यो ब्राह्मणेभ्यो नमः। सर्वेभ्यो ऋषेभ्यो नमः। सर्वेभ्यो तीर्थेभ्यो नमः। एतत् कर्म प्रधान देवताभ्यो नमः। सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। सुमुखस्यैकदन्तस्य कपिलो गजकर्णकः लम्बोदरस्य विगजो विघ्ननाशो विनायकः ब्रह्मकेतुर्गणाध्यक्षो बालचन्द्रो गजानन द्वादशैतानि नामानि सूर्यादपि विद्यारम्भे विवाहे च प्रवेशे निर्गमे तथा सङ्ग्रामे सङ्कटे चैव विघ्नस्तस्य न जायते। शुक्लाम्बरधरं देवं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये अभीप्सिद्ध्यार्थसिद्ध्यर्थं पूजितो जहसुरागणैः स्वविघ्नहरस्तस्मै श्रीगणाधिपतये नमः। सर्वमङ्गलमङ्गल्ये तथाधिके शरणे त्र्यम्बके गौरि नारायणि नमोऽस्तु ते। सर्वदा सर्वकार्येषु नास्ति तेषां मङ्गलं हृदयस्थो भगवान् मङ्गलाय तनो हरि तदेव लगनं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव विद्याबलं दैवबलं तदेव लक्ष्मीपते तेऽङ्घ्रियुगस्मरामि। लाभस्तेषां जयस्तेषां कुतस्तेषां पराजयः येषामिन्द्रिवरस्यामो हृदयस्थो जनार्दनः। यत्र योगेश्वरः कृष्णो यत्र पार्थो धनुर्धरः तत्र सेव्यर्भूतिर्ध्रुवानेतद्मतिर्मम। अनन्याश्चिन्तयन्तो मां ये जनाः पर्युपासते तेषां नित्याभियुक्तानां योगक्षेमं वहाम्यहम्। स्मृते सकलकल्याणं भाजनं यत्र जायते पुरुषं तमजं नित्यं व्रजामि शरणं हरिम्। सर्वेष्वारम्भकार्येषु तजस्ते भुवनेश्वरा देवादिसन्तु नः सिद्धिं ब्रह्मेशा जनार्दना। विस्मेशं मागमं दुण्डिं वन्दे काशीं गुहां गङ्गा भवानी मणिकर्णिकां वक्रतुण्डा महाकाय कोटिसूर्यसमप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा। विनायकं गुरुं भानुं ब्रह्म विष्णु महेश्वरान् सरस्वती प्रणम्यादौ धर्मकामार्थसिद्धये सिद्धिबुद्धिसहिताय श्रीमन्महागणाधिपतये नमः। मङ्गलमूर्तये नमः।